ॐ श्रीमते रामानुजाय नमः। अथ आदित्य द्वादशनाम स्तोत्रम्। एकचक्रो रतो यस्य दिव्य कनकभूषितः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नाम, द्वितीयः कनकभूषितः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशु, षष्ठमं चैव त्रिलोचनः, सप्तमं हरिदश्वाश्च, अष्टमं तु विभावसुः, नवमं दिनकृत् प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रयीमूर्तिः, द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखप्रणशनं चैव सर्वदुःखं च नश्यति। इति श्री आदित्यद्वादशनामस्तोत्रम्।